ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु ठञधिकारस्य आर्हीयप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। तस्मिन् अष्टमे पाठे सर्वादौ वयं तत्र वार्तिकम् एकं नैव सूत्रं पठितवन्तः। गोद्व्यजो संख्यापरिमाणाश्वादेर्यत् इति। तत्र तस्य निमित्तं संयोगोत्पात्तौ इत्यस्य अनुवर्तनं भवति। गोशब्दात् द्व्यचः च शब्दात् तत्र असंख्यापरिमाणाश्वादेः नाम संख्यावाचकः न सह स्यात् शब्दः, परिमाणवाचकः न स्यात्। अश्वादिगणे पठितः च यदि सः शब्दः स्यात् तर्हि तस्मात् यत् प्रत्ययः न भवति। अन्यथा गोशब्दात् द्व्यचवाचकाच्च शब्दात् द्व्यचकाच्च शब्दात् सः यत् प्रत्ययः भवति इति तस्य अर्थः दृष्टः। ततः गोर्निमित्तं संयोगः उत्पातो वा गव्यः इति उदाहरणम् अस्माभिः तत्र पठितम्। तत्र द्व्यचः उदाहरणानि दृष्टानि। यशस्यः, धन्यः, स्वर्ग्यः इत्यादीनि उदाहरणानि तत्र अस्माभिः दृष्टानि। तदनन्तरं प्रत्युदाहरणविचारः अपि अत्र प्रवृत्तः। यथा गोद्व्यचः किं विजयस्य वैजयिकः। विजय इत्यस्मात् शब्दात् तु तत्र अयं यत् प्रत्ययः न भवति, यतः अयं गोशब्दोऽपि नास्ति, द्व्यच अपि नास्ति। तदनन्तरम् असंख्या इत्यादि किं पञ्चानां पञ्चकम् अर्थात् पञ्चानां निमित्तं पञ्चकं। तदनन्तरं सप्तकम् इत्यपि अस्माभिः पठितं। तदनन्तरं तत्र प्रास्थिकम् इति उदाहरणमपि तत्र दृष्टं। खारीकम् इमानि सर्वाणि अपि प्रत्युदाहरणत्वेन एव अस्माभिः तत्र दृष्टानि। अश्वादिगणस्थरूपाणि अपि तत्र दृष्टानि। आश्विकम् इति। ततः तत्र आश्मिकम् इत्यपि रूपं पठितं, साधितं। तदनन्तरं सूत्रम् अस्माभिः पठितं ब्रह्मवर्चसादुपसङ्ख्यानम् इति। तत्र ब्रह्मवर्चस इत्यस्मात् शब्दादपि तस्य निमित्तम् इत्यस्मिन् अर्थे तत्र अस्माभिः यत् इति प्रत्ययः भवति इति च पठितम्। एवं खलु। ततः तत्र रूपं साधितं ब्रह्मवर्चस्यम् इति। अग्रिममेव सूत्रम् अस्माभिः तत्र पठितं। पुत्रात् छच इति। तत्र दृष्टं यच्चाद्यत् नाम चकारात् सूत्रच्चाग्रहणसामर्थ्यात् यत् इत्यपि प्रत्ययः तत्र भवति। पुत्रीयः पुत्र्यः इति उदाहरणद्वयं तत्र अस्माभिः साधितं। तदनन्तरं सर्वभूमिपृथिवीभ्यामणयम् इति सूत्रं पठितं। तस्य निमित्तं संयोगोत्पात्तौ इत्येव सोऽपि विषयः भवति। अतः तत्र सर्वभूमेः निमित्तं संयोगः उत्पातः वा सार्वभौमः इति रूपम् अस्माभिः साधितम्। एवमेव पृथिव्याः संयोगः उत्पातः वा पार्थिवः इति च रूपं तत्र अस्माभिः साधितम्।
तत्र उभयपदवृद्धिविषये उक्तं सर्वभूमिशब्दात् अनुषदिकादिषु सर्वभूमिशब्दः अनुषदिकादिषु पठ्यते न अनुषदिकादिनां चैत्यनेन तत्र तस्य नाम उभयपदवृद्धिः भवति इति। तदनन्तरं तस्येश्वरः इति सूत्रम् अस्माभिः पठितं। तत्रैव युगपद अग्रिममेव सूत्रं तत्र विदित इति च इत्यपि सूत्रम् अस्माभिः पठितम्। तत्र क्रमशः उदाहरणानि दृष्टानि। अर्थद्वये अपि सर्वभूमेः ईश्वरः सर्वभूमौ विदितो वा यः सः सार्वभौमः भवति इति उदाहरणं दृष्टम्। एवमेव पृथिव्याः ईश्वरः पृथिव्यां विदितः वा सः पार्थिवः भवति इत्यपि उदाहरणं तत्र दृष्टं। तदनन्तरं लोकसर्वलोकाट्ठञ् इत्यस्मात् इति सूत्रं पठितं। तत्र लोक इत्यस्मात् शब्दात् सर्वलोक इत्यस्मात् च शब्दात् तत्र विदितः इत्यस्मिन् अर्थे अस्माभिः उदाहरणं साधितं लौकिकः इति। लोकेषु विदितः अथवा लोके विदितः विदित इति शब्दस्य अर्थः अपि प्रसिद्धः अथवा ज्ञातः इति दृष्टः। तत्र उक्तम् अनुषदिकादित्वात् उभयपदवृद्धिः भवति नाम सर्वलोकशब्दादपि अयं ठञ् भवति इति कृत्वा उभयपदवृद्धिः तत्र जायते। सार्वलौकिकः इत्यपि रूपं तत्र सिद्धं भवति इति। तदनन्तरम् अग्रिमं सूत्रम् अस्माभिः तत्र पठितं तस्य वापः इति। वापः नाम वपनं। तदेव तत्र उक्तमेव उप्यते अस्मिन् इति वापः क्षेत्रं। तत्र कर्मणि घञ् वर्तते, अतः यस्मिन् उप्यते सः वापः भवति अथवा क्षेत्रं, क्षेत्रस्य नामान्तरं भवति। तत्र प्रस्थस्य वापः प्रास्थिकम् इत्येकम् उदाहरणं। द्रोणस्य वापः द्रौणिकं, खार्याः वापः खारीकम् इत्यादीनि उदाहरणानि तत्र अस्माभिः साधितानि। तदनन्तरम् अग्रिमं सूत्रम् अस्माभिः पठितं पात्रात्ष्ठन् इति। तत्र तस्य वापः इत्यस्य एव अर्थस्य अनुवर्तनं भवति। अतः पात्र इति शब्दात् तस्य वापः इत्यस्मिन् अर्थे ष्ठन् प्रत्ययः भवति इति तस्य अर्थः अस्माभिः दृष्टः। ष्ठनः पक्षे तत्र पात्रिकं पात्रिकी इति उदाहरणद्वयं साधितं। पात्रिकम् अर्थात् किञ्चन क्षेत्रं, पात्रिकी नाम काचित् क्षेत्रभक्तिः नाम क्षेत्रस्य भागविशेषः इति तत्र विशिष्टः अर्थः दृष्टः। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्य अष्टमः पाठः तत्र सम्पन्नः। इदानीं तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्य अस्य तत्र नवमः पाठः आरब्धो भवति। तत्र नवमे अस्मिन् पाठे सर्वादौ वयं सूत्रम् अग्रे पठन्तः स्मः। तच्च सूत्रं भवति एवं तदस्मिन् वृद्ध्याय लाभशुल्कोपदादीयते इति वर्तते सूत्रम्। अस्य पदच्छेदः पदपरिचयः आदौ अस्माभिः वर्तते ज्ञातव्यः। तत्र सूत्रे प्रथमं पदं भवति तत् इति। इदं पदं प्रथमाविभक्तेः एकवचनान्तं भवति।
समीचीनं। ततश्च तत्र अस्मिन् इति अपरं पदं भवति। सप्तम्यन्तमिदं पदं भवति। अग्रिमं पदं भवति वृद्ध्याय लाभशुल्कोपदादीयते इति। समीचीनं। नैव, वृद्ध्याय लाभशुल्कोपदाः इति अग्रिमं पदं भवति। अत्र प्रथमान्तं पदम् अस्ति इदं। प्रथमाविभक्तेः बहुवचनान्तं भवति। अग्रे दीयते इति क्रियापदं भवति। ततः प्रकृति यत् समस्तपदम् अस्ति तस्य विग्रहः कर्तव्यः। वृद्धिश्च आयश्च लाभश्च एवं खलु। शुल्कश्च उपदा च वृद्ध्याय लाभशुल्कोपदाः इत्येवं रीत्या अस्य विग्रहः उच्यते। नाम अत्र इतरेतरयोगद्वन्द्वसमासः भवति। प्रकृतसूत्रं प्रति तद्धिताः न्यायप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति एते अधिकाराः आयान्ति। ततः अस्माभिः अत्र सूत्रार्थः भवति ज्ञातव्यः। तत्र व्याख्याता किं कथयति इति पश्यामः। वृद्धि आय लाभ शुल्क उपदा एषां द्वन्द्वात् प्रथमा बहुवचनं इतरेतरयोगद्वन्द्वः अत्र वर्तते। स च अस्माभिः दृष्ट एव। सम्यक्। अग्रे कथयति ननु तर्हि दीयते इति कथम् एकवचनम् इत्यतः आह। नाम तदस्मिन् वृद्ध्याय लाभशुल्कोपदा दीयते। शुल्कोपदाः इति तु अस्ति बहुवचनम्। एवं खलु। तत्र शाकल्यलोपः दृष्ट्या नाम मध्ये विसर्गश्रवणं न जायमानं वर्तते। एवं किल। अतः तत्र वृद्ध्याय लाभशुल्कोपदाः इति तु बहुवचने, दीयते इति च एकवचने कथमेवं सङ्गच्छते इति तत्र जिज्ञासा जायते। अतः तस्याः जिज्ञासायाः उपशमनं करोति। कथयति वृद्धिर्दीयते इति क्रमेण मूले पश्यन्तु। वृद्धिर्दीयते इति क्रमेण प्रत्येकं सम्बन्धात् एकवचनं। प्रकृते एकवचनं वर्तते। अतः तत्र एकवचने विद्यमानस्य क्रिया दीयते इति क्रियापदस्य प्रत्येकं शब्देन सह क्रमेण अन्वयः भवति। वृद्धिर्दीयते, ततश्च आयः दीयते, लाभः दीयते, शुल्कः दीयते, उपदा दीयते। एवं रीत्या परस्परं क्रमेण अन्वयवशात् प्रकृते सङ्गतिः कर्तव्या। कथयति एवञ्च नाम तदनन्तरम् अग्रे सूत्रार्थं व्याख्याता अस्माकं कृते बोधयन् अस्ति। तत्र मूले तु ग्रन्थकारेण एतावदुक्त्वा ततः परं तत्र सूत्रार्थस्य न साक्षात् उदाहरणं दत्तं वर्तते, परन्तु व्याख्याता सूत्रार्थस्य विषये कथयन् अस्ति। किं कथयन् अस्ति चेत् एवञ्च तदस्मिन् वृद्धिर्दीयते, तत् अस्मिन् वृद्धिः दीयते। तत् इति तत्र तन्नाम प्रथमान्तं पदम् इति खलु उक्तम् अस्माभिः। तदस्मिन् वृद्ध्याय लाभशुल्कोपदा दीयते इति।
तर्हि प्रकृते प्रत्ययः यः विधेयः सः प्रत्ययः अपि प्रथमान्तादेव विधेयः इति अत्र स्पष्टः भवति विषयः। यद्यपि तत्र वयम् उदाहरणे अस्मिन् विषये इतोपि स्पष्टतां तत्र प्राप्स्यामः। समीचीनम्। अतः तत्र नाम सूत्रार्थे अग्रे कथयन् अस्ति व्याख्याता तद् अस्मिन् वृद्धिर्दीयते तदस्मिन् आयो दीयते एवं किल तदस्मिन् लाभो दीयते एवं किल तदस्मिन् शुल्को दीयते तदस्मिन् उपदा दीयते। उपदा इत्यस्य शब्दस्य कः अर्थः भवति इति वयम् अग्रे ज्ञास्यामः। यदा अस्य उदाहरणं तत्र अस्माकं पुरतः स्पष्टं भविष्यति ततः तत्र उपदा इत्यस्य शब्दस्यापि अर्थः स्फुटः भविष्यति। एवं किल कथयति इत्यर्थेषु नाम क्रमेण एतेषु अर्थेषु तत् अस्मिन् इति अर्थः अपि सूत्रादेव आगतः खलु तदस्मिन् इति। अतः कथयति इत्येतेषु अर्थेषु प्रथमान्तात् पश्यन्तु तत् इति प्रथमान्तं पदमित्युक्तं खलु अतः प्रथमान्तादेव अत्र प्रत्ययो भवति इति ज्ञेयं। कथयति प्रथमान्तात् यथा विहितं ठयादयः स्युरित्यर्थः नाम ठयादयः प्रत्ययाः भवन्ति इति अर्थः अत्र ज्ञातव्यः इति भावः। समीचीनम्। इति तु सूत्रस्य अर्थः। अधुना वयम् अस्य सूत्रस्य तत्र उदाहरणानि द्रक्ष्यामः। अग्रे कानि उदाहरणानि कथं कथमत्र प्रदत्तानि वर्तन्ते इत्यस्मिन् विषये वयं ज्ञास्यामः। व्याख्याता कथयति पञ्चक इति एवं रीत्या एवं खलु। तर्हि तत्र मूले पश्यन्तु पञ्च अस्मिन् वृद्धिः आयः लाभः शुल्कम् उपदा वा दीयते इति। नाम क्रमशः अत्र एकम् उदाहरणं क्रमशः येषु अर्थेषु भवितुमर्हति सर्वेष्वपि। किं पञ्च अस्मिन् वृद्धिः दीयते इति पञ्चकः पञ्च अस्मिन् आयः दीयते इति पञ्चकः पञ्च अस्मिन् लाभः दीयते इति तत्र पञ्चकः पञ्च अस्मिन् शुल्कं दीयते इति पञ्चकः पञ्च अस्मिन् उपदा दीयते इत्यपि पञ्चकः। एवं रीत्या तत्र इमानि रूपाणि क्रमशः इमानि उदाहरणानि तत्र सिद्ध्यन्ति इति भावः। समीचीनम्। किं कथयति व्याख्याता संख्याया इति कन् एवं खलु। प्रत्ययविधानं तु अस्माभिः पूर्वं पठितमेव वर्तते किल। अतः सूत्रं संख्याया अतिरन्तायाः कन् इति यत् पूर्वं पठितं तेनैव सूत्रेण अत्र कन् प्रत्ययः अर्थस्तु भिद्यते अर्थभेदस्तु अस्ति एव। समीचीनम्। अतः तत्र अर्थः कः भवद्भिः अत्र उदाहरणं यद् एकमेव दृष्टं तस्य अर्थः गृहीतः किल। नाम अत्र पञ्च इति नाम पञ्चकः नाम कश्चन व्यवहारः इति दानादानस्य कश्चन व्यवहारः भवति अयं पञ्च इति। एवं किल। तर्हि यस्मिन् व्यवहारे
पञ्चवृद्धिः दीयते नाम वृद्धित्वेन वृद्धिरूपेण पञ्च इति दीयते। पञ्चनाणकानि वा पञ्च तत्र भूखण्डविशेषाः वा पञ्चकाष्ठविशेषाः वा यत्किमपि एवं किल। अतः तादृशः अयं व्यवहारः पञ्च इत्युच्यते इति भावः। एवं किल। तत्र अग्रे अर्थानपि कथयिष्यति। वृद्धिः नाम का, आयः नाम कः, लाभः नाम कः, शुल्कं नाम किम्, उपदा च नाम का इति सर्वम् अग्रे कथयिष्यते। सद्यः उदाहरणानि साधयामः, अग्रे एतेषां स्पष्टता नूनमेव अस्माकं भविष्यति। समीचीनम्। तर्हि तत्र अग्रे कथयति व्याख्याता। शतिकः शत्यः, मूले पश्यन्तु। शतिकः शत्यः कथं विग्रहः, व्याख्याता विग्रहं प्रदर्शयति। शतम् अस्मिन् वृद्धिः, आयः, लाभः, शुल्कः, उपदा वा दीयते, अर्थात् शतम् अस्मिन् वृद्धिः दीयते, शतम् अस्मिन् आयः दीयते, शतम् अस्मिन् लाभः दीयते, शतम् अस्मिन् शुल्कः दीयते, शतम् अस्मिन् उपदा दीयते इति वा विग्रहः। इति विग्रहः नाम एवं रीत्या अत्र विग्रहः उच्यते। तर्हि प्रकृते शतशब्दात् यः प्रत्ययः विधीयते सः प्रत्ययः अस्माभिः पूर्वं पठितः वर्तते। शताच्चठन्यतावशतौ, शताच्चठन्यतावशते इति रूपं भवति। तच्च रूपम् अस्माभिः पूर्वमेव तत्र पठितं भवति। एवं किल। तर्हि ठनः पक्षे शतिकः इति रूपं भवति। अपि च तत्र कनः पक्षे क्षन्तव्यं यतः पक्षे शत्यम् इति रूपं भवति, यच्च अस्माभिः पूर्वमपि साधितमेव। समीचीनम्। ततः तत्र अग्रिमं रूपं पश्यन्तु। साहस्र इति, सहस्रम् अस्मिन् दीयते इत्यादि विग्रहः। नाम सहस्रं वृद्धिः अस्मिन् दीयते, सहस्रम् अस्मिन् आयः दीयते, सहस्रम् अस्मिन् लाभः दीयते, सहस्रम् अस्मिन् शुल्कः दीयते, सहस्रम् अस्मिन् उपदा दीयते इत्येवं रीत्या अस्यापि विग्रहः अत्र ज्ञेयः। समीचीनम्। अत्र पश्यति, अत्र वदति शतमानसहस्रविंशतिकादण इति सूत्रं पूर्वं पठितं खलु। तेन सूत्रेण प्रकृते अण् इति प्रत्ययः विधीयते। सम्यक्। साहस्रः इति रूपं सिद्धं भवति इति उदाहरणानि उक्तानि। एतेषाम् उदाहरणानाम् अस्माकम् इतोपि पूर्णतया स्पष्टता भवति यदि वयं तत्र वृद्धिः नाम का, आयः नाम कः, लाभः नाम कः इत्येतेषामपि अर्थं सूक्ष्मतया जानीमः। अतः एतेषाम् एकवारम् अर्थं दृष्ट्वा पुनः एषु उदाहरणेषु यदि वयं चिन्तनं कुर्मः तर्हि पूर्णतया एव तत्र अस्माकं स्पष्टता भवति। सम्यक्। तदर्थं कथयति अग्रे पश्यन्तु। रक्षानिर्वेश इति। रक्षानिर्वेशविषये तु तत्र पश्चात् कथयिष्यति, परन्तु ततः पूर्वं मूले वृद्ध्यादिशब्दानां विषये कथयन् अस्ति, अर्थविषये कथयन् अस्ति। किं कथयति पश्यन्तु। उत्तमर्णेन मूलातिरिक्तं ग्राह्यं वृद्धिः इति। उत्तमर्णः यः भवति, यः ऋणं ददाति, यः ऋणं स्वीकरोति, सः अधमर्णः। एवं खलु।
तर्हि तत्र उच्यते उत्तमनिर्णयेन मूलातिरिक्तं ग्राह्यं वृद्धिः, नाम मूलातिरिक्तं नाम मूलं यावद्धनं सः दत्तवान्, एवं खलु, तदतिरिक्तं ग्राह्यं नाम तस्य उपरि यत् यः तत् ट्याक्स् भवति इति कथयामः खलु, अथवा इण्ट्रेस्ट् इति कथयामः खलु अद्यतनभाषया, सा वृद्धिः इत्युच्यते। ततश्च ग्रामादिषु स्वामिग्राह्यो भागः आयः इति च उक्तम्। नाम ग्रामादिषु स्वामिग्राह्यः भागः नाम स्वामी यः भवति, अद्यत्वे ग्राममुख्यः पञ्च इति कथयन्ति अद्यतनभाषासु, सः तदेव आपत्कालाय अथवा ग्रामस्य अन्यविधसेवायै रक्षणाय वा समानरूपेण सर्वेषु आवण्टनाय वा यं भागं गृह्णाति, यस्य भागस्य ग्रहणं तस्मात् परिवारात् करोति, सः भागः आयः इत्युच्यते। एवं खलु, अग्रे कथयति वृद्ध्याय लाभः, अग्रिमः शब्दः लाभः इति वर्तते खलु, अतः तद्विषये कथयति विक्रेत्रा मूल्यात् अधिकग्राह्यं लाभः इत्युच्यते। एवं किल, नाम विक्रेत्रा नाम यः विक्रयणं तत्र करोति, एवं खलु, सः यावत् मूल्यं भवति तावन्न, परन्तु तस्मात् किञ्चित् अधिकमेव यदि स्वीकरोति वा न वा, तर्हि सः तद् अधिकं यत् तेन अर्जितं सः लाभः भवति। समीचीनम्। अग्रे उच्यते वृद्ध्याय लाभः शुल्कः इति, अग्रिमः शब्दः वर्तते शुल्क इति। एवं खलु, तद्विषये कथयन् अस्ति रक्षा निर्वेशः राजभागः शुल्कः इति। तत्र कथयति रक्षा प्रजापरिपालनं, रक्षा भवति प्रजायाः परिपालनं, तदर्थः निर्वेशः भृतिः। किमुक्तं रक्षा निर्वेशः राजभागः शुल्कः, तदर्थं यः निर्वेशः उच्यते सः निर्वेशः भृतिः इत्युच्यते। एवं खलु, राजा प्रजायां यदा पश्यति अत्र क्लेशः जातः तत्र क्लेशः जातः, एवं रीत्या क्वचित् दुर्भिक्षं जातं, क्वचित् प्रवाहः आगतः, तत्समये ते द्रष्टव्याः, एवं किल। अतः तादृशः राजभागः यः देयः भवति राज्ञः कृते भृतिः इत्युच्यते। सः रक्षानिर्वेशः इत्युच्यते। एवं खलु, तत्र रक्षानिर्वेशः राजभागः शुल्कः इति शुल्कशब्दस्य अर्थः भवति। इदानीम् उत्कोच शब्दस्य अर्थविषये अग्रे कथयन् अस्ति। किं कथयन् अस्ति चेत् तत् पश्यन्तु। मह्यं किञ्चित् दत्तम्, आदौ मूले उक्तम् उत्कोच उपदा। आम्, वस्तुतः अस्माभिः उत्कोचशब्दस्य अर्थः ज्ञेयः इति नास्ति, अस्माभिस्तु उपदा इति शब्दस्य अर्थः तत्र ज्ञातव्यः वर्तते। एवं खलु, उपदा इत्यस्य अर्थो भवति उत्कोचः। उत्कोचः च नाम कः इति अस्मिन् विषये अस्माभिः अत्र द्रष्टव्यं वर्तते। एवं किल, तत्र
व्याख्याता कथ्यते मह्यं किञ्चित् दत्तं चेत् तव राजद्वारे अनुकूलो भवामि इति। एवं खलु मह्यं यदि ईषद् दास्यसि किमपि सुवर्णमुद्राः वा अथवा तावद्धनं वा इत्यादि इत्यादि तर्हि राजदरबारे अहं तव अनुकूलः एव स्थास्यामि, नाम तव कार्यं कारयिष्यामि अथवा तव कार्यं यथा सिद्ध्येत् तदर्थं किमपि अग्रे राज्ञः सकाशे गत्वा कथयिष्यामि यदि मम कृते किमपि धनं दास्यति इति। तदेव कथयति अनुकूलः भवामि इत्यादि समयं कृत्वा, नाम इत्यादि निश्चयविशेषं कृत्वा, परस्परम् इत्यादि अवगमनं कृत्वा, इत्यादि वचनस्य दानादानं कृत्वा यद् गृह्यते, नाम यत् स्वीक्रियते तदुत्कोचित्युच्यते। तस्य कृते उत्कोचः इति कथयामः इति भावः इत्यर्थः। अयम् अर्थः अत्र ज्ञेयः इति भावः। समीचीनं। तर्हि पश्यन्तु, इदानीं भवन्तः उपरि उक्तानि उदाहरणानि यदि द्रक्ष्यन्ति, किं पञ्च अस्मिन् वृद्धिः, आयः लाभः शुल्कम् उपदा वा दीयते, सः अयं व्यवहारः पञ्चकः भवति इति। समीचीनम्। अतः एतेषां शब्दानाम् अर्थज्ञानेन विशिष्टस्यापि अर्थस्य अत्र अस्माकं ज्ञानं भवति, सूत्रार्थस्य च पूर्णतया अत्र अस्माकं ज्ञानं भवत्येव। समीचीनं। ततः अग्रे अत्र किम् उच्यते तद् द्रष्टव्यम्। अग्रे अत्र एकं वार्तिकं वर्तते, तच्च वार्तिकम् अधुना अस्माभिः वर्तते पठनीयम्। किं कथयति चेत् चतुर्थ्यर्थ इति मूले पश्यन्तु, चतुर्थ्यर्थे उपसङ्ख्यानम्, नाम तदस्मै वृद्ध्यादि दीयते इति उपसङ्ख्यातव्यम् इत्यर्थः इति। पूर्वं तु किमुक्तं, तदस्मिन् वृद्ध्याय लाभशुल्कोपदा दीयते, नाम अस्मिन् नाम तत्र व्यवहारादि अथवा कर्मविशेषः वा तत्र अध्याहर्तव्यः भवति। सम्यक्। तत्र वार्तिककृता उच्यते, किमुच्यते, चतुर्थ्याः अर्थः, चतुर्थ्यर्थः तस्मिन् चतुर्थ्यर्थे, एवं खलु। उपसङ्ख्यानं नाम वचनं कर्तव्यं, तस्य अर्थः अपि उक्तः, तदस्मै वृद्ध्याय दीयते इत्युपसङ्ख्यातव्यम् इत्यर्थः। तदस्मिन् इति सूत्रे उक्तं वर्तते, परन्तु तदस्मै इत्यपि वक्तव्यम् इत्यर्थः। एवं खलु। किमर्थं, किं प्रयोजनं, यतोहि तादृश अर्थे अपि प्रयोगाः दृश्यन्ते, अतः तथा वक्तव्यम् इति भावः। समीचीनं। ततः तत्र उच्यते, उदाह्रियते। अग्रे तु अन्यः विषयः, परन्तु उदाहरणं नाम व्याख्यायाम् अन्यः विषयः, उदाहरणम् अस्माभिः द्रष्टव्यम्। उदाहरणमस्ति, पञ्च अस्मै वृद्ध्यादिर्दीयते पञ्चको देवदत्तः इति। एवं खलु। तादृशाः अपि प्रयोगाः दृश्यन्ते, अतः वार्तिककृता तथा उक्तं। पञ्च अस्मै वृद्धिः दीयते, पञ्च अस्मै आयः दीयते, पञ्च अस्मै व्यवहारः दीयते, पञ्च अस्मै शुल्कं दीयते, पञ्च अस्मै उपदा दीयते, उपदा नाम उत्कोचः दीयते, अतः अयं देवदत्तः यः वर्तते सः पञ्चकः वर्तते। पञ्चकः इति देवदत्तस्य विशेषणमत्र सम्पन्नं भवति। यदि चतुर्थ्यर्थे उपसङ्ख्यानम् इति कथयामः तर्हि चतुर्थ्याः अर्थाः सम्प्रदानम् इति भवति खलु, तादर्थ्यत्वं वा इति भवति खलु। अतः एवमपि वक्तव्यम् अथवा एवं वक्तव्यम् इति कथयति
तत्र वार्तिककारः अथवा वार्तिकेन इदं वचनं ज्ञातं भवति। सम्यक्। अग्रे कथयति, समम् अब्राह्मणे दानम् इति वद अधिकरणत्वविवक्षा वा इति। नाम समम् अब्राह्मणे दानम् इति अस्य अभिप्रायः कः इति चेत् तत्र चतुर्थ्यर्थे उपसङ्ख्यानम् इत्यस्य वचनस्य कथनं नापि क्रियते यदि, तर्हि यथा समम् अब्राह्मणे दानम् इति प्रयोगस्य सिद्धिः जायते, तद्वत् एव पञ्च अस्मिन् दीयते इति पञ्चकः देवदत्तः इत्यादि रूपमपि साधयितुं शक्यते, क्लेशो नास्ति इत्युच्यते। यतोहि तत्र एतादृशे एव अर्थे प्रयोगः दृश्यते। प्रयोगश्च कः? तदेव समं ब्राह्मणे इति। तत्र अर्थः अयमेव अस्ति, अब्राह्मणाय दानं समम् इति। तत्र कस्मिंश्चित् प्रसङ्गे इत्थमुच्यते, ब्राह्मणाय वा दानं ददातु, अब्राह्मणाय वा दानं ददातु, तत्तु समं नाम तुल्यमेव वर्तते। कस्मिंश्चित् प्रसङ्गे तदिदम् उक्तं वर्तते, नाम इदं तुल्यमेव वर्तते, अत्र भेदो नास्ति। वस्तुतः तत्र अब्राह्मणे दानम् इत्युच्यते, परन्तु अब्राह्मणाय दानम् इत्येव तत्र अर्थो वर्तते। तर्हि तत्र कथम् अब्राह्मणाय दानम् इति अर्थः सङ्गच्छते इति चेत् तत्र उच्यते यथाक्रमं नैव, तत्र उच्यते अधिकरणविवक्षा वा इतिवत् अधिकरणविवक्षा वा। नाम अत्र यथा सम्प्रदानस्य अधिकरणविवक्षया सप्तमी विभक्तिः दृश्यमाना वर्तते ब्राह्मणे इत्यत्र, यद्यपि सः ब्राह्मणः तत्र सम्प्रदानमेव, तथापि तस्मिन् अधिकरणं विवक्ष्यते। अधिकरणस्य विवक्षाद्वारा तत्र सप्तमी विभक्तिः या वर्तते तस्याः सङ्गतिः क्रियते। एवं खलु? अतः तत्र एवं रीत्या पञ्च अस्मिन् वृद्ध्यादिः दीयते इति पञ्चकः देवदत्तः इत्यपि उदाहरणं साधयितुं शक्यते, कष्टं नास्ति। तत्रापि सम्प्रदाने अधिकरणविवक्षया सप्तम्या एव निर्वाहः कर्तुं शक्यते इति भावः। तदेव कथयति अग्रे, व्याख्याता तदेव कथयन्नस्ति। एवञ्च तदस्मै वृद्ध्यादि दीयते इत्युपसङ्ख्यातव्यमित्यर्थः इति। नैव अग्रे एवञ्च मया गतपङ्क्तिः एव पठिता, अग्रे पठन्नस्मि। एवञ्च सम्प्रदानस्य एव अधिकरणत्वविवक्षया, सम्प्रदानं यद् वर्तते तस्मिन्नेव अधिकरणत्वविवक्षा कर्तव्या। अधिकरणत्वविवक्षया इष्टसिद्धेः उपसङ्ख्यानम् इदं नादर्तव्यम् इति भावः। नाम इष्टसिद्धेः यदुपसङ्ख्यानं यद् वार्तिककृता उच्यमानं वर्तते तस्य आदरः न कर्तव्यः इति। तद् अतिरिक्तं वचनम् इत्येव तत्र मन्तव्यं। वस्तुतः तस्य वचनस्य तत्र अपेक्षा एव नास्ति भोः इति कथयन्नस्ति। एवं किल इति युक्त्या प्रकृते वार्तिकस्य निरासोऽपि उक्तः वर्तते, परन्तु वार्तिककारेण तथा उच्यमानं वर्तते कृत्वा वार्तिकवचनमपि अत्र पुरतः आनीय अस्माकं सविधे उपस्थापितं ग्रन्थकारेण। सम्यक्। अग्रे अस्मिन् सूत्रे तावत् एतावानेव विशेषः। अत्र एतत् वार्तिकसहिते सूत्रे इति भावः। सम्यक्। ततश्च अत्र
अग्रिमं सूत्रम् अधुना आरभ्यते। तच्च सूत्रं भवति एवं। पूर्णार्धाठन् इति। तत्र पूर्णार्धात् इति एकं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं पदमिदं भवति। द्वितीयञ्च ठन् इति पदं भवति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। प्रकृते तदस्मिन् वृद्ध्याय लाभशुल्कोपदादीयते इति समग्रमपि सूत्रम् अनुवर्तते। ततश्च तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति इमानि च सूत्राणि तत्र अनुवर्तन्ते। सम्यक्। ततः सूत्रस्य अर्थः कर्तव्यः। यद्यपि मूले तु सूत्रार्थविषये विशेषेण किमपि न उक्तं, कस्य अयम् अपवादः इति तु उक्तं। तत्र मूले उच्यते, किमुच्यते चेत् यथाक्रमं ठक् टिठनोरपवादः इति। नाम यथाक्रमं तत्र ठक् प्रत्ययः यः भवति, अपि च टिठन् इति यः प्रत्ययः भवति, तयोः द्वयोः प्रत्यययोः अयं पूर्णार्धाठन् इत्यनेन विहितः यः ठन् वर्तते सः अपवादः भवति इत्युच्यते। एवं खलु? अग्रे अस्य सूत्रार्थः अपि ज्ञातव्यः। सूत्रार्थे विशेषः अस्ति। यथा पूरणशब्दात् तत्र किं ग्राह्यं तदपि ज्ञातव्यं वर्तते। एवं खलु? तत्र कथयति तस्मिन् वृद्ध्यादिदीयते इत्यर्थे अर्थः तु स एव ग्राह्यः, प्राक्तनः एव। तस्मिन् वृद्ध्यादि दीयते इत्यर्थे पूर्णप्रत्ययान्तात् अर्धशब्दाच्च, नाम पूर्णप्रत्ययः एकः अग्रे तस्य पूर्णे डट् इत्यादि सूत्रपठनवेलायां पठिष्यते, अत्रैव तद्धितेषु एव। पूर्णप्रत्ययान्तात् अर्धशब्दाच्च, अपि च अर्धशब्दः यः वर्तते तस्माच्च शब्दात्। समीचीनम्। अपि च कीदृशात्? प्रथमान्तात् इत्यपि उक्तं। तत्रापि अवधानं कर्तव्यम्। एवं खलु? प्रथमान्तात् ठञ् इति प्रत्ययः भवति इति अस्य तत्र सूत्रस्य अर्थः भवति। तर्हि अयं विषयः स्पष्टतया ज्ञायते यत् अत्र प्रथमान्तेभ्यः प्रत्ययः भविष्यति इति। समीचीनं। किञ्च तत्र शब्दाभ्यां द्वाभ्यां, नाम अपूर्णप्रत्ययान्ताः ये सन्ति शब्दाः तेभ्यः भविष्यति। किञ्च अर्धशब्दाच्च प्रत्ययः अत्र भविष्यति। कथयति व्याख्याता द्वितीयकः तृतीयिकः इति उदाहरणद्वयं दत्तं। तर्हि पश्यन्तु, मूले अपि कथयति, मूले एतद्उक्तमेव, यथाक्रमं ठक् टिठनोरपवादः, नाम एषः तत्र ठक् प्रत्ययः यः प्राप्तः भवति आर्हादगोपुचसंज्ञापरिमाणात् ठक्। एवं खलु? अपि च अर्धाच्चेति वक्तव्यम् इत्यनेन तत्र टिठन् प्रत्ययस्य विधानपक्षे तद्वार्तिकं पठितमासीत् खलु, तस्य ठनः। अपि च किमुक्तं? ठक् टिठनः न, ठनः न, ठक् ठक् टिठनः, नाम अनयोः द्वयोरेव अयम् अपवादो भवति इति। अस्तु, तर्हि तत्र पूर्णार्थकसङ्ख्यातः आरभ्यते, उदाह्रियते। तत् किं? द्वितीयिकः तृतीयिकः इति रूपद्वयं पूर्णार्थकसङ्ख्यावाचकात् उदाहृतं वर्तते। सम्यक्। तत्र कथयति आर्हादगोपुचसंख्यापरिमाणाठके इति
ठकोपवादष्ठन् इति। ठकोपवादष्ठन् ठकोपवादहष्ठन् सम्यक् सम्यगेव। ठक् यः वर्तते तस्य अपवादभूतः एषः ष्ठन् इति प्रत्ययः भवति इति भावः। समीचीनम्। अतः तत्र द्वितीय ठन् द्वितीय ठ तस्य इकादेशः द्वितीय इक यकारोत्तरवर्ती यः अकारः तस्य लोपः भवति। द्वितीय इक द्वितीयिक इति रूपं तत्र सिद्धं भवति। समीचीनम्। एवमेव अर्धिक इति कथयति। अर्धिक इति रूपमपि तत्र इत्थमेव सिद्ध्यति। नैव ततः पूर्वं तृतीयिकः इत्यपि वर्तते खलु। तर्हि तस्य कथं तत्र विग्रहः अपि च द्वितीयकः इत्यस्य च कः अर्थः तत्र अस्माभिः ज्ञातः। तदेव द्वितीयः वृद्ध्यादिः अस्मिन् दीयते इति द्वितीयिकः। तृतीयः वृद्ध्यादि अस्मिन् दीयते इति तृतीयिकः। एवं रीत्या तत्र ज्ञेयं। सम्यक्। ततः अर्धिक इति शब्दः अग्रे उच्यते। कथं विग्रहः तदुच्यते। अर्धम् अस्मिन् वृद्ध्यादि दीयते इत्यर्थः। सम्यक्। नाम यस्मिन् अर्धम् एव दीयते तत्र कथयति अर्धः चेति वक्तव्यम् इति टिठनोपवादष्ठन्। नाम अत्र अर्धः चेति वक्तव्यम् इत्यनेन टिठन् इति प्राप्तः भवति, परन्तु प्रकृतसूत्रेण तत्र ठन् इति प्रत्ययः भवति। सम्यक्। यद्यपि टिठनः अपि ठ अवशिष्यते, ठनः अपि ठ अवशिष्यते, तथापि टिठन् कुतो न भवति? कुतः प्रकृतिष्ठन् एव विहितः अस्मिन् अर्थे इति चेत् कथयति अग्रे। टिठनि तु स्त्रियां ङीप् स्यात्। नाम यदि टिठन् स्यात् तर्हि तु स्त्रियां तत्र ङीप् प्रत्ययः स्यात्। सः अस्मिन् अर्थे नापेक्षितः। अस्मिन् अर्थे तत्र टाबेव अपेक्षितः। अतः अर्धिका टापि सति इत्थं भवति अर्धिका इत्येव। तदेव अग्रे कथयन् अस्ति व्याख्याता। अर्धिका इति तु टावेव इष्यते। अर्धिका इत्यत्र तु टापः एव ग्रहणम् अत्र भवति। टाप् एव अत्र इष्टः अस्ति इति। समीचीनम्। इति अयं कश्चन विशेषः अत्र भवति। अर्धिकः इति रूपं सिद्धं। तत्र अग्रे कथयन् अस्ति। अर्धशब्दः रूपकस्यार्धे रूढः इति। नाम अर्धशब्दः यः वर्तते सः रूपकस्य अर्धे नाम अर्धभागे रूढो वर्तते अर्धशब्दः। एवं खलु। कथयति रूपकं नाम किं? तस्य अपि तस्य रूपकशब्दस्य अपि इतोपि रूपकशब्दस्यापि इतोपि सरलतया अर्थं कथयन् अस्ति। किं? रूप्यस्य कार्षापणस्य इत्यर्थः। नाम रूप्यस्य इत्यस्य अर्थो भवति कार्षापणस्य इति। समीचीनं। तर्हि एतावान् विषयः अस्मिन् उदाहरणे भवति। अस्मिंश्च सूत्रे भवति। पूर्णार्धात् ठन् इत्यत्र टिठनः अपवादः एषः इति अस्माभिः दृष्टमेव। समीचीनं। ततः अग्रे उच्यते। किमुक्तं तत्र अर्धशब्दः रूपकस्य अर्थः रूढः। रूढशब्दविषये न पठितम् अस्माभिः, तद्विषये अपि पठामः। कथयति आदौ रूपकस्य इत्यस्य अर्थः उक्तः। रूप्यकस्य कार्षापणस्य इत्यर्थः। रूढ इत्यस्मिन् विषये किमुक्तम्? अन्यथा अर्धशब्दस्य रूप्यकसापेक्षत्वात् असामर्थ्यं स्यात् इति भावः इति। एवं खलु। नाम रूढः वर्तते। यदि रूढत्वं यदि न स्वीक्रियेत तर्हि का पत्तिः प्रकटिता? अन्यथा अर्धशब्दस्य रूप्यकसापेक्षत्वात् असामर्थ्यं स्यात्। नाम अर्धशब्दस्य तु रूप्यकसापेक्षत्वं स्यात् यदि रूढत्वं तस्य नोच्यते
तर्हि असामर्थ्यं स्यात्, तर्हि सामर्थ्यमत्र न स्यात्। सामर्थ्यं यदि न स्यात् तर्हि प्रकृते तद्धितोत्पत्तिः न स्यात्। यतः तद्धितोत्पत्त्यर्थमपि सामर्थ्यस्य अपेक्षा भवति इति भावः। एवं खलु। अतः अर्धशब्दः यः अस्ति सः रूप्यकार्धे रूढः भवति। रूप्यकञ्च प्रकृते उक्तमेव कार्षापणं कार्षापणस्य इति। एवं किल। तत्र अग्रे कथयन्नस्ति रूपकस्य अर्धे रूढः इत्यत्र प्रमाणं मृग्यम्। एवं खलु। नाम रूपकस्य इत्यस्य अर्थः अर्धे रूढः इति यदुच्यते खलु, तदिदं किं प्रमाणमादाय उच्यते अथवा क्व इदं विनिगमकं वर्तते इति तु द्रष्टव्यं वर्तते इति भावः। समीचीनं। मृग्यम् अर्थात् अन्वेषणीयं वर्तते इति भावः। सम्यक्। अग्रे कथयति असामर्थ्यं तु नित्यसापेक्षत्वाद् वारयितुं शक्यमित्याहुः। नाम असामर्थ्यं यद् वर्तते तत्तु नित्यसापेक्षत्वात्। एवं खलु। तत्र उक्तं खलु उपरि विप्रतिपत्तिः प्रकटिता खलु, अन्यथा अर्धशब्दस्य रूपकसापेक्षत्वात् असामर्थ्यं स्यात् इति भावः इति उक्तं खलु। तर्हि असामर्थ्यस्य तु निवारणं कर्तुं शक्यते। कुतः? नित्यसापेक्षत्वं प्रकृते वर्तते। नित्यसापेक्षत्वात् वारयितुं शक्यते इति। एवं खलु। अर्धिकः इति रूपं साधितं खलु। तदेव तत्र अर्धन् शब्दः रूप्यकस्य आर्धे रूढः इति च उक्तं। रूढि इति नाम इति यदि न प्रतिपाद्यते, नाम रूप्यकार्थे रूढः वर्तते इति न उच्यते, तर्हि अर्धशब्दस्य रूप्यकसापेक्षत्वात् नाम रूप्यकत्वं तस्य वर्तते, असामर्थ्यं स्यात्, नाम असामर्थ्यं भवति इति। तद्धितप्रत्ययाय अपेक्षिता योग्यता न लभ्यते इति भावः। एवं खलु। ततः अग्रे कथयति। किं कथयति चेत् आम् एषा युक्तिः तु दर्शिता एव। नाम असामर्थ्यं च नित्यसापेक्षत्वात् वारयितुं शक्यमित्याह। सामर्थ्यं प्रकृते नित्यसापेक्षत्वं भजते इति कृत्वा तत्र नैव असामर्थ्यं तु अत्र नित्यसापेक्षत्वात् वारयितुं शक्यते। नित्यसापेक्षत्वं प्रकृते कयोः चिन्त्यते इति विषयः स्पष्टः कर्तव्यः वर्तते। अर्धशब्दः यः वर्तते खलु, अथवा तत्र अर्ध इत्यस्मात् शब्दात् अस्माभिः विग्रहः खलु करिष्यते। अर्धः वृद्ध्यादिः अस्मिन् दीयते अथवा अर्धं वृद्ध्यादिः अस्मिन् दीयते। यतः अर्थशब्दः साक्षात् सूत्रे एव खलु पठ्यमानः वर्तते अर्थ इति। तर्हि अर्ध अस्मिन् दीयते इत्यस्मिन् अर्थे तस्य दानं सम्भवति। अतः तस्य तद्दानस्य तत्र अर्धशब्दः यः वर्तते तस्य तत्र तस्मिन् अर्थे यः विधीयते ठन् प्रत्ययः तस्य ठनः नित्यसापेक्षत्वं भवति। अन्यथा अर्धिक इति शब्दः कथं वा सिद्ध्येत् इति उच्यमानं वर्तते। अतः अत्र असामर्थ्यं वर्तते। अतः प्रत्ययोत्पत्तिः अथवा तद्धितोत्पत्तिः न स्यात् इति तु अस्माभिः न शङ्कनीयं। तत्र सन्ति उपायाः, ते उपायाः तत्र आश्रयणीयाः भवन्ति इति भावः। समीचीनं। ततः तत्र अग्रे उच्यते। अग्रे सूत्रं वर्तते, अग्रिमं सूत्रम् अधुना वयं प्रविशामः। तच्च एवं भागाद्यच्च। सूत्रे त्रीणि पदानि सन्ति। भागात् इति एकं, तदनन्तरं यत् इति द्वितीयं, च इति च तृतीयम्।
एवं खलु। तदनन्तरं प्रकृते किं किम् अनुवर्तते तद्द्रष्टव्यं वर्तते आदौ अस्माभिः। व्याख्याता कथयति तदस्मिन् वृद्ध्याधिदीयते इति इत्यर्थे, नाम प्रकृते तदस्मिन् वृद्ध्याय लाभशुल्कोपदा दीयते इत्यस्य अनुवर्तनं भवति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येतेषां च शब्दानां तत्र अनुवर्तनं भवत्येव। सम्यक्। ततः प्रकृते सूत्रार्थः कर्तव्यः वर्तते। एवं किल अग्रे व्याख्याता कथयन्नस्ति, व्याख्याता सूत्रार्थमेव कथयन्नस्ति। तदस्मिन् वृद्ध्यादि दीयते इत्यर्थे भागशब्दात् प्रथमान्तात् यत् प्रत्ययः स्यादित्यर्थः। यत् प्रत्ययस्य विधानम् एतेन सूत्रेण क्रियते। सम्यक्। ततः प्रकृते किं किम् उदाहरणं, नाम ततः पूर्वं कथयन्नस्ति किं चाठन् इति मूले पश्यन्तु। सूत्रार्थः यः कृतः तत्र कथयन्नस्ति ग्रन्थकारः चाठन्, अर्थात् भागाद्यच्च यत् प्रत्ययस्तु भवत्येव, परन्तु च प्रत्ययः इति तत्र पठितः इति कृत्वा तत्र ठन् इत्यपि प्रत्ययः भवति इति भावः। समीचीनम्। ततः अग्रे उदाहरणानि अस्माभिः द्रष्टव्यानि वर्तन्ते। सूत्रार्थस्तु दृष्टः एव। पूर्वसूत्रात् अनुकृष्यते इति शेषः। चाठन् गतसूत्रं किं वर्तते, पूर्णार्धाठन् इति यत् सूत्रं वर्तते, तस्मात् सूत्रात् अस्यापि अपकर्षणम् अथवा किमुक्तम् अनुकृष्यते, तस्मात् सूत्रात् अस्य अनुकर्षणं भवति, नाम अत्र स्वीकारः भवति इति भावः। एवं किल। ततः तत्र उच्यते भागशब्दोऽपि रूपकस्य अर्थः इति। मूले पश्यन्तु, भागशब्दोऽपि रूपकस्य अर्धे रूढः इति। नाम रूपकं यद् भवति तस्य रूपक इति शब्दस्य अर्धे रूढः भवति। अर्धशब्दोऽपि रूपके रूढः इत्युक्तं खलु पूर्वम्। अर्धशब्दः रूपकस्य अर्धे रूढः। प्रकृते भागशब्दः यः वर्तते सः अपि रूपकस्य यः अर्धभागः भवति तस्मिन् अर्थे अयं शब्दः रूढः भवति इति। समीचीनं। तर्हि किमर्थमेवं कथयति, तद् अर्थस्पष्टतायै एवम् अस्ति एषः कथयन् प्रकृते। अतः तत्र कथयति वर्तते इति शेषः। भागशब्दोऽपि रूपकस्य अर्धे वर्तते, मूले उक्तं खलु अर्धे रूढः वर्तते। वर्तते इत्यपि तत्र क्रियापदस्य योजनं कर्तव्यम् इत्यर्थः। तर्हि तत्र उदाह्रियते किं पश्यन्तु, मूले भागः वृद्ध्यादिः अस्मिन् दीयते इति भाग्यम् इत्युच्यते। वा न वा? भागः वृद्ध्यादिः अस्मिन् दीयते इति भाग्यम्। कः? यत् प्रत्ययः। केन? प्रकृते यत् सूत्रं पठ्यमानं वर्तते, भागाद्यच्च इत्यनेन। एवं खलु। ततश्च तत्र भागिकं शतं चार्थन् इत्यपि उक्तं खलु। अत्र ठन् अपि प्रत्ययः भवति अत्र इति भावः। भाग्या भागिका विंशतिः, स्त्रीलिङ्गे तत्र टाप् भविष्यति। अतः भाग्या भागिका विंशतिः इति इमानि च रूपाणि तत्र सेत्स्यन्ति।
अस्मिन् पाठे तावत् एतावानेव विशेषः अत्र विचार्यते। तत्र अग्रिमं पाठम् आदाय पुनः वयम् उपस्थिताः भविष्यामः। अग्रिमं सूत्रं च स्वीकृत्य अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्य अस्य अस्माकं क्रमे नवमः एषः पाठः। अष्टमः न, नवमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।